इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्य वार्ताः। अद्य विश्वे अन्ताराष्ट्रिय योग दिवसः आचर्यते। न्यूयॉर्क नगरे संयुक्तराष्ट्रसंघस्य मुख्यालयतः उत्सवस्य नेतृत्वं करिष्यति प्रधानमन्त्री नरेन्द्रमोदी। प्रधानमन्त्री मोदी अमेरिकादेशे स्वास्थ्यक्षेत्रस्य अकादम्याः प्रौद्योगिक्याः अर्थव्यवस्थायाश्च विशिष्टजनैः सह अमिलत्। पाकिस्तानाधारित आतंकवादिनं साजिद मीरं वैश्विक आतंकवादी इति निर्दिष्टुं संयुक्तराष्ट्रसंघस्य भारत अमेरिका देशयोः प्रस्तावः चीनदेशेन रोधितः। भारतीय क्रीडकः एचएस प्रणोयः तथा परुपल्ली कश्यपश्च ताइपे ओपन बैडमिंटन प्रतियोगितायाः पुरुषाणाम् एकल प्रागुपान्तचक्रं प्रविष्टौ। अपि च अद्य सायंकाले बेंगलुरुनगरे अस्य वर्षस्य सैफ चैम्पियनशिप इत्यस्यां स्पर्धायां पाकिस्तानं विरुध्य भारतीय पुरुष पादकन्दुक क्रीडादलस्य सामुख्यं भविष्यति। अथ वार्ताः विस्तरेण। अद्य आसंसारं अन्ताराष्ट्रिय योग दिवस समारोहः परिपाल्यते। प्रधानमन्त्री नरेन्द्रमोदी न्यूयॉर्क नगरे संयुक्त राष्ट्र मुख्यालये अस्य समारोहस्य नेतृत्वं विदधाति। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् भारतस्य संस्कृतिः, सामाजिकी संरचना, आध्यात्मिकता, आदर्शश्च सर्वदैव जनानां योजनाय, स्वीकरणाय, अंगीकारकरणाय च सन्ति। योवं प्रति प्रतिबद्धतां दर्शयितुं अशीत्यधिकैकशताधिकसंख्याकाः देशाः सम्मिलिताः भविष्यन्तीति अपेक्ष्यते। एकस्मिन् दृश्यश्रव्यसन्देशे प्रधानमन्त्री अवोचत् यत् योगः वैश्विकभावः संजातोऽस्ति। विषयेऽस्मिन् गौरवं प्रकटयन् श्रीमोदी अकथयत् यत् विश्वस्मिन् योगस्य प्रसारः वसुधैव कुटुम्बकम् इति भावनायाः प्रसारः अस्ति। अन्ताराष्ट्रिय योग दिवसस्य राष्ट्रियस्तरीय समारोहस्य नेतृत्वं मध्यप्रदेशस्य जबलपुरनगरे उपराष्ट्रपतिः श्रीजगदीप धनखड़ः अकरोत्। रक्षामन्त्री राजनाथसिंहः उक्तवान् यत् गर्वस्योऽयं विषयः यत् विश्वः भारतस्य संस्कृतिं न केवलं परिजानाति अपितु अंगीकारमपि कुर्वन्नस्ति। श्रीसिंहः अन्ताराष्ट्रिय योग दिवसावसरे आईएनएस विक्रान्तस्योपरि अग्निवीरान् सम्बोधयन्नासीत्। अद्य तेन योगाभ्यासोऽपि तत्रैव कृतः। प्रधानमन्त्री मोदी संयुक्तराज्य अमेरिका मिश्रदेशयोः स्वकीयायाः पञ्चदिवसीय यात्रायाः प्रथमचरणे ह्यः रात्रौ न्यूयॉर्क नगरं सम्प्राप्तः। वायुस्थानके तस्य भव्यं स्वागतं विहितम्। भारतीय समुदाय सम्बद्धजनैः सघोषं स्वागतं कृतम्। प्रधानमन्त्री स्वकीयायाः यात्रायाः शुभारम्भं प्रतिष्ठितेन गणितज्ञेन श्रीमता नसीम निकोलस तालिब इत्यमुना सह चर्चा पुरस्सरं विहितवान्। तदनन्तरं प्रधानमन्त्रिणा प्रसिद्धेन बौद्ध विदुषा पद्मश्री बॉब थुर्मनेन सह चर्चा विहिता। तेन विषयेऽस्मिन् विचार विनिमयो विहितः यत् कथं वैश्विक संकटानां समने बौद्ध मूल्यानि मार्गदर्शक प्रकाशकत्वेन कार्यं कर्तुं शक्नुवन्तीति। श्रीमोदी निवेशकेन ब्रिज वाटर एसोसिएट्स इत्यस्य सहसंस्थापकेन रे डेलियो इत्यमुना सह अपि अमिलत्। तेन आर्थिक विकास दिशि कार्याचरणाय विचार विनिमयो विहितः। श्रीमोदी टेस्ला मोटर इत्यस्य मुख्य कार्यकारी अधिकारिणा एलन मस्क इत्यमुना सह चर्चाम् अकरोत्। श्रीमस्कः अवोचत् यत् सः भारतस्य भविष्यं विचिन्त्य उत्साहितः अस्तीति। सः उक्तवान् च यत् विश्वस्य कस्यचिदपि महद्देशस्य तुलनायां भारते सम्भावना अधिका अस्ति। तेनोक्तमपि यत् सः प्रधानमन्त्रिणः मोदिनः प्रशंसकः अस्तीति। मस्केन प्रोक्तं यत् सः अग्रिमे वर्षे भारतं गन्तुकामोऽस्ति। प्रधानमन्त्रिणा मोदिना प्रख्यात अर्थशास्त्रिणा नोबेल पुरस्कार विजेतृणा आचार्य पॉल रोमणेन सह अपि विचार विनिमयो विहितः। प्रधानमन्त्रिणा कृषि, विपणन, आभियान्त्रिकी, स्वास्थ्य, विज्ञान, प्रौद्योगिक्यादिभिः
सम्बद्धानां प्रतिष्ठितानां अमेरिकी शिक्षाविदां समूहेन सह अपि विचारविमर्शः कृतः। चर्चेयं भारतस्य नूतन शिक्षानीतेः अन्तर्गतं अनुसन्धान सहयोगेन सह द्विपक्षीय अकादम्याः आदान प्रदानाधारिता आसीत्। श्वः श्रीमोदिनः वाशिंगटन नगरे व्हाइट हाउस इत्यस्मिन् भवने औपचारिकं स्वागतं भविष्यति, यत्र च सः श्रीबाइडेनेन सह उच्चस्तरीय संगोष्ठ्यां भागं भजिष्यति। अमेरिकायाः राष्ट्रपतिः तस्य पत्नी च रात्रिभोजनस्य आयोजनं श्रीमोदिनः स्वागते कुरुतः। प्रधानमन्त्री मोदी श्वः एव अमेरिकायाः सर्वोच्चसदनं सम्बोधयिष्यति। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। चीनदेशेन भारत अमेरिका देशयोः संयुक्तराष्ट्रे पाकिस्तानस्थ लश्कर आतंकवादी साजिद मीर इत्यमुं वैश्विक आतंकवादी रूपेण अभिनामन प्रस्तावं प्रतिपादितम्। ध्यातव्यमस्ति यत् भारत अमेरिका देशौ साजिद मीर इत्यमुं मुम्बई आतंकवादी घटनायां संलिप्ततायाः कारणेन वैश्विक आतंकवादी रूपेण अभिनामयितुम् इच्छतः। गतदिवसे बीजिंग सर्वकारेण संयुक्त राष्ट्र सुरक्षा परिषदः 67-12,000 संख्यकायाः अलकायदा प्रतिबन्ध समित्याः वैश्विक आतंकवादिनां नामयुतानां कृष्णसूचिकायां साजिद मीरस्य नामांकनं, मीरस्य सम्पत्तीनां परिग्रहणं, यात्रा प्रतिबन्धः, शस्त्र प्रतिबन्धः चेत्येतेभ्यः अमेरिका द्वारा प्रस्तावितस्य भारतेन सह नामितस्य प्रस्तावम् अवरोधितम्। भारतीय ऋतुविज्ञान विभागः उक्तवान् यत् अग्रिमेषु द्विदिवसेषु ओडिशा, गांगेय पश्चिम बंगाल, झारखंड, बिहार, पूर्वी उत्तर प्रदेश चेत्येतेषां केषुचित् भागेषु प्रावृषायाः प्रारम्भः भविष्यति इति मन्यते। ऋतुविज्ञान विभागेन उक्तं यत् अस्मिन् कालावधौ दक्षिण प्राय द्वीपीय भारतस्य केषुचित् भागेषु अपि प्रावृषायाः प्रारम्भः भवितुं सम्भाव्यते। विभागेन संसूचितमस्ति यत् अग्रिमेषु पञ्चसु दिवसेषु मध्यप्रदेशं समेत्य पूर्वी भारते अधिकतम तापमाने त्रिपरिमापकांकतः पञ्चमापकांकानां अपचितिः भवितुं सम्भाव्यते। राष्ट्रिय कैडेट कोर इत्याख्येन प्रशिक्षुबलेन अद्य अन्ताराष्ट्रिय योग दिवसं परिपालितम्। अखिलेपि राष्ट्रे प्रसारितेषु विविधेषु स्थानेषु प्रायशः 11,00,000 प्रशिक्षुबलाः योगसत्रेषु भागं गृहीतवन्तः। दिल्ली कैंट इत्याख्ये सैन्यावासक्षेत्रे राष्ट्रिय कैडेट कोर इत्यस्य महानिदेशकः लेफ्टिनेंट जनरल गुरुवीर सिंहः इत्यनेन कार्यक्रमस्य अध्यक्षतां विहितम्। बैडमिंटन क्रीडायाम् अस्य वर्षस्य ताइपेई ओपन प्रतिस्पर्धायां भारतीय क्रीडिका तान्या हेमन्तः अद्य स्वीया प्रतिद्वन्दिनी एग्नेस कोरोसी इत्यमुं पराजित्य अग्रिमे चरणे स्थानं प्राप्तवती। सा श्वः ताइवान देशीयां क्रीडिकां टी वाई ताई इत्यमुं सम्मुखीं करिष्यति। एतत्पूर्वं भारतीय क्रीडकौ एच एस प्रणोयः, पारुपल्ली कश्यपश्च पुरुष एकलस्पर्धायां स्वप्रतिद्वन्दिनं पराजित्य प्रागुपान्तचक्रं प्रविष्टवन्तौ। विश्व बैडमिंटन क्रीडकानां सूच्यां नवमसंख्यके स्थाने आसीनः एचएस प्रणोयः ताइवान देशीयं लिन यू सीन इत्यमुं सारल्येन पराजितवान्। भारतीय पुरुष पादकन्दुकदलम् अद्य सायंकाले दक्षिण एशिया फुटबॉल परिसंघस्य 23,000 प्रतियोगितायां बेंगलुरू नगरस्य श्री कांतिराबा क्रीडांगणे पाकिस्तान दलं सम्मुखी करिष्यति। एषा स्पर्धा 7:30 समारप्स्यते। दक्षिण एशिया पादकन्दुक परिसंघस्य अस्यां 14th प्रतिस्पर्धायां 8 भागं भजन्ति। एषां दलानां विभाजनं समूहद्वये कृतमस्ति। प्रथमे गणे भारतं, कुवैतं, नेपाल, पाकिस्तान इति दलानि सन्ति, एवं द्वितीये गणे लेबनान, मालदीव, भूटान, बांग्लादेशाश्च सन्ति।